सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणि नमोऽस्तुते। अथ द्वितीयोऽध्यायः। सूत उवाच धन्योऽहमधिमान्योऽहं पाविदोऽहं मदात्मभिः यत्पृष्टं सुमहत्पुण्यं पुराणं वेदविश्रुतं तदहं सम्प्रवक्ष्यामि सर्वश्रुत्यर्थसम्मदं रहस्यं सर्वशास्त्राणाम् आगमानामनुत्तमम् नत्वा तत्पदपङ्कजं सुललितमुक्तिप्रदं योगिनां ब्रह्मादैर्यभिसेविदं स्तुतिपरर्ध्येयं मुनीन्द्रैर्सदा वक्ष्याम्यद्य सविस्तरं बहुरसं श्रीमत्पुराणोत्तमं भक्त्या सर्वरसालयं भगवती नाम्ना प्रसिद्धं द्विजाः या विद्येत्यभिधीयते श्रुतिपदे शक्तिसदाध्यापरा सर्वज्ञा भवबन्धचेत्ति निपुणा सर्वाशये संस्थिता दुर्ज्ञेया सुदुरात्मभिश्च मुनिभिर्ध्यानस्पदं प्रापिता प्रत्यक्षा भविदीह सा भगवती सिद्धिप्रदा स्यात् सदा सृष्टाखिलं जगदिदं सदसत्स्वरूपं शक्त्या स्वया त्रिगुणया परिपाति विश्वं संहृत्य कल्पसमये रमते तदैका तं सर्वविश्वजननीं मनसा स्मरामि ब्रह्मा सृजत्यखिलमेतदिति प्रसिद्धं पौराणिकैश्च कथितं खलु वेदविद्भिः विष्णोस्तु नाभिकमले किल तस्य जन्म तैरुक्तमेव सृजते न हि सस्वतन्त्रः विष्णुस्तु शेषशयने स्वपतीति काले तन्नाभिपद्ममुकुले खलु तस्य जन्म आधारदां किल गदो सहस्रमौलिः सम्बोध्यतां स भगवान् हि कथं मुरारिः एकार्णवस्य सलिलं रसरूपमेव पात्रं विना न हि रसस्थितिरस्ति कच्चित् या सर्वभूतविषये किल शक्तिरूपा तां सर्वभूतजननीं शरणं गतोऽस्मि योगनिद्रामिलीताक्षं विष्णु दृष्ट्वाम्बुजे स्थितः अजस्तुष्टावयां देवी तामहं शरणं व्रजे तां धृत्वा सगुणां मायां मुक्तिदां निर्गुणां तदा वक्ष्ये पुराणमखिलं शृण्वन्तु मुनयस्त्विह पुराणमुत्तमं पुण्यं श्रीमद्भागवताभिधम् 18 श्लोकास्तत्र तु संस्कृताः स्कन्धा 12 चैवात्र कृष्णेन विहिता शुभाः 300 पूर्णमध्यायाः 18 स्मृताः 20 प्रथमे तत्र द्वितीये 12 तु 30 चैव तृतीये तु चतुर्थे 25 35 तदाध्यायाः पञ्चमे परिकीर्तिताः 31 तदा षष्ठे 40 सप्तमे अष्टमे तत्त्वसङ्ख्याश्च 50 नवमे तथा 13 तु सम्प्राप्त्वा दशमे मुनिना किल तदा चैकादश स्कन्धे 24 चतुर्दशैव चाध्याय 12 मुनिसत्तमाकाम् एवं संख्या समाख्याता पुराणेऽस्मिन् महात्मना 18 संख्या च परिकीर्तिता सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चैव पुराणं पञ्चलक्षणं निर्गुणाया सदा नित्या व्यापिका प्रकृता शिवा योगगम्याखिलाधारा तुरीया च संस्थिता तस्यास्तु सात्विकी शक्ति राजसी तामसी तदा महालक्ष्मी सरस्वती महाकालीदिता त्रयाः तस्य त्रयः तासां तिसृणां शक्तीनां देहाङ्गीकारलक्षणः सृष्ट्यर्थं च समाख्यातः सर्गशास्त्रविशारदैः हरिद्रुहिणरुद्राणां समुत्पत्तिस्तदस्मृतः पालनोत्पत्तिनाशार्थं प्रतिसर्गस्मृतो हि सः सोमसूर्योद्भवानां च राज्ञां वंशप्रकीर्तनं हरिहिरण्यकशिप्वादीनां वंशास्ते परिकीर्तिताः स्वायम्भुवमुखानां च मनुना परिवर्णनं कालसंख्या तदा तेषां तत्तन्मन्वन्तराणि च
तेषां वंशानुकथनं वंशानुचरितं स्मृतं पञ्चलक्षणयुक्तानि भवन्ति मुनिसत्तमाः सपादलक्ष्यं च तदा भारतं मुनिना कृतम् इतिहास इति प्रोक्तं पञ्चमं वेदसम्मतं शौनक उवाच कानि तानि पुराणानि ब्रूहि सुतः सविस्तरं कति संख्यानि सर्वज्ञ श्रोतुकामा वयं द्विहा कलिकालविभीतास्मो नैमिषारण्यवासिनः ब्रह्मणात्र समादिष्टा चक्रं दत्त्वा मनोमयम् कथितं तेन न सर्वान् गच्छन्त्वेतस्य पृष्ठतः नेमि संशीर्यते यत्र सदेशः पावनस्मृतः कलेस्तत्र प्रवेशो न कदाचित् सम्भविष्यति तावितिष्ठन्तु तत्रैव यावत् सत्ययुगं पुनः तच्छ्रुत्वा वचनं तस्य गृहीत्वा तत्कदानकं चालयन् निर्गतस्तूर्णं सर्वदेशदृक्षया प्रेत्यात्रच्चालयं चक्रं नेमिशीर्णोऽत्र पश्यतः तेनेदं नैमिषं प्रोक्तं क्षेत्रं परमपावनं कलिप्रवेशो नैवात्र तस्मात् स्थानं कृतं मया मुनिभिः सिद्धसङ्कैश्च कलिभीतैर्महात्मभिः पशुहीना कृता यज्ञाः पुरोडाशादिभिः किल कालातिवाहनं कार्यं यावत् सत्ययुगागमः भाग्ययोगेन सम्प्राप्तः सुदत्वं चात्र सर्वथा कदाद्य पुराणं हि पावनं ब्रह्म संविदं सूतशुश्रूषवः सर्वे वक्ता त्वं मदिमानथ निर्वाप्याराद्वयं नूनम् एकचित्तास्तदैव च त्वं सूदभवदीर्घायु तावत्त्रय विवर्जितः कथयाद्य पुराणं हि पुण्यं भागवतं शिवं यत्र धर्मार्थकामानां वर्णनं विधिपूर्वकं विद्यां प्राप्य तया मोक्षः कथितो मुनिना किल द्वैपायनेन मुनिना कथितं यच्च पावनं न तृप्यामो वयं सूत कदां श्रुत्वा मनोरमां सकलगुणगणानाम् एकपात्रं पवित्रम् अखिभुवन मातुर्न आद्यवद्यद्विचत्रं निखिलमगणानां नाशकृत्काममन्दकं प्रकटय भगवत्या नामयुक्तं पुराणम् इति श्रीदेवी भागवते प्रथमस्कन्धे द्वितीयोऽध्यायः सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बिके गौरी नारायणी नमोऽस्तुते।